श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। वप्रप्राकारजघनां विपुलाम्बुवनाम्बरां वप्रप्राकारजघनां विपुलाम्बुवनाम्बरां शतघ्नीशूलकेशान्तां अट्टालकवतंसकां शतघ्नीशूलकेशान्तां अट्टालकवतंसकां वप्रप्राकारजघनां विपुलाम्बुवनाम्बरां शतघ्नीशूलकेशान्तां अट्टालकवतंसकां मनसेव कृतां लङ्कां निर्मितां विश्वकर्मणा मनसेव कृतां लङ्कां निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः द्वारमुत्तरमासाद्य चिन्तयामास वानरः मनसेव कृतां लङ्कां निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासनिलयप्रख्यम् आलिखन्तमिवाम्बरम् कैलासनिलयप्रख्यम् आलिखन्तमिवाम्बरम् दीयमानमिवाकाशम् उच्छ्रितैर्भवनोत्तमैः दीयमानमिवाकाशम् उच्छ्रितैर्भवनोत्तमैः कैलासनिलयप्रख्यम् आलिखन्तमिवाम्बरम् दीयमानमिवाकाशम् उच्छ्रितैर्भवनोत्तमैः सम्पूर्णां राक्षसैर्घोरैः नागैर्भोगवतीमिव सम्पूर्णां राक्षसैर्घोरैः नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टाम् कुबेराधुषितां पुरा अचिन्त्यां सुकृतां स्पष्टाम् कुबेराधुषितां पुरा सम्पूर्णां राक्षसैर्घोरैः नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराद्युषितां पुरा दंष्ट्रिभिर्बहुभिः शूरैः शूलपट्टिशपाणिभिः दंष्ट्रिभिर्बहुभिः शूरैः शूलपट्टिशपाणिभिः रक्षितां राक्षसैर्घोरैः गुहामाशीविषैरिव रक्षितां राक्षसैर्घोरैः गुहामाशीविषैरिव दंष्ट्रिभिर्बहुभिः शूरैः शूलपट्टिशपाणिभिः रक्षितां राक्षसैर्घोरैः गुहामाशीविषैरिव तस्याश्च
तस्याश्च महतीं गुप्तिम् तस्याश्च महतीं गुप्तिं सागरं च समीक्ष्य सः सागरं च समीक्ष्य सः तस्याश्च महतीं गुप्तिम् तस्याश्च महतीं गुप्तिं सागरं च समीक्ष्य सः सागरं च समीक्ष्य सः रावणं च रिपुं घोरम् रावणं च रिपुं घोरं चिन्तयामास वानरः चिन्तयामास वानरः रावणं च रिपुं घोरम् रावणं च रिपुं घोरं चिन्तयामास वानरः चिन्तयामास वानरः तस्याश्च महतीं गुप्तिं सागरं च समीक्ष्य सः रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हरयो आगत्यापीह हरयो भविष्यन्ति निरर्थकाः भविष्यन्ति निरर्थकाः आगत्यापीह हरयो आगत्यापीह हरयो भविष्यन्ति निरर्थकाः भविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि शक्या जेतुं सुरैरपि न हि युद्धेन वै लङ्का न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि शक्या जेतुं सुरैरपि आगत्यापीह हरयो भविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि इमां तु विषमां दुर्गाम् इमां तु विषमां दुर्गां लङ्कां रावणपालिताम् लङ्कां रावणपालिताम् इमां तु विषमां दुर्गाम् इमां तु विषमां दुर्गां लङ्कां रावणपालिताम् लङ्कां रावणपालिताम् प्राप्यापि स महाबाहुः प्राप्यापि स महाबाहुः किं करिष्यति राघवः किं करिष्यति राघवः प्राप्यापि स महाबाहुः प्राप्यापि स महाबाहुः किं करिष्यति राघवः किं करिष्यति राघवः इमां तु विषमां दुर्गां लङ्कां रावणपालितां प्राप्यापि स महाबाहुः किं करिष्यति राघवः अवकाशो न सान्त्वस्य अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते राक्षसेष्वभिगम्यते अवकाशो नु सान्त्वस्य अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते राक्षसेष्वभिगम्यते न दानस्य न भेदस्य न दानस्य न भेदस्य नैव युद्धस्य दृश्यते नैव युद्धस्य दृश्यते न दानस्य न भेदस्य न दानस्य न भेदस्य नैव युद्धस्य दृश्यते नैव युद्धस्य दृश्यते अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्नामेव हि गतिः चतुर्नामेव हि गतिः वानराणां महात्मनां वानराणां महात्मनां चतुर्नामेव हि गतिः चतुर्नामेव हि गतिः वानराणां महात्मनां वानराणां महात्मनां वालिपुत्रस्य नीलस्य वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः मम राज्ञश्च धीमतः वालिपुत्रस्य नीलस्य वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः मम राज्ञश्च धीमतः चतुर्नामेव हि गतिः वानराणां महात्मनां वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः यावज्जानामि वैदेहीं यावज्जानामि वैदेहीं यदि जीवति वानवा यदि जीवति वानवा यावज्जानामि वैदेहीं यावज्जानामि वैदेहीं यदि जीवति
वा न वा यदि जीवति वा न वा तत्रैव चिन्तयिष्यामि तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजाम् दृष्ट्वा तां जनकात्मजाम् तत्रैव चिन्तयिष्यामि तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजाम् दृष्ट्वा तां जनकात्मजाम् यावज्जानामि वैदेहीं यदि जीवति वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजाम् ततः स चिन्तयामास ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः मुहूर्तं कपिकुञ्जरः ततः स चिन्तयामास ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः रामस्याभ्युदये रतः गिरिशृङ्गे स्थितस्तस्मिन् गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः रामस्याभ्युदये रतः ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः अनेन रूपेण मया अनेन रूपेण मया न शक्या रक्षसां पुरी न शक्या रक्षसां पुरी अनेन रूपेण मया अनेन रूपेण मया न शक्या रक्षसां पुरी न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः क्रूरैर्बलसमन्वितैः प्रवेष्टुं राक्षसैर्गुप्ता प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः क्रूरैर्बलसमन्वितैः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः उग्रौजसो महावीर्या उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः बलवन्तश्च राक्षसाः उग्रौजसो महावीर्या उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे वञ्चनीया मया सर्वे जानकीं परिमार्गता जानकीं परिमार्गता वञ्चनीया मया सर्वे वञ्चनीया मया सर्वे जानकीं परिमार्गता जानकीं परिमार्गता उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गता लक्ष्यालक्ष्येण रूपेण लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया रात्रौ लङ्कापुरी मया लक्ष्यालक्ष्येण रूपेण लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालो मे प्रवेष्टुं प्राप्तकालो मे कृत्यं साधयितुं महत् कृत्यं साधयितुं महत् प्रवेष्टुं प्राप्तकालो मे प्रवेष्टुं प्राप्तकालो मे कृत्यं साधयितुं महत् कृत्यं साधयितुं महत् लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालो मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः दुराधर्षां सुरासुरैः तां पुरीं तादृशीं दृष्ट्वा तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां
दुराधर्षां सुरासुरैः दुराधर्षां सुरासुरैः हनुमांश्चिन्तयामास हनुमान् चिन्तयामास विनिश्वस्य मुहुर्मुहुः विनिश्वस्य मुहुर्मुहुः हनुमांश्चिन्तयामास हनुमान् चिन्तयामास विनिश्वस्य मुहुर्मुहुः विनिश्वस्य मुहुर्मुहुः तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनुमान् चिन्तयामास विनिश्वस्य मुहुर्मुहुः केनोपायेन पश्येयम् केनोपायेन पश्येयम् मैथिलीं जनकात्मजाम् मैथिलीं जनकात्मजाम् केनोपायेन पश्येयम् केनोपायेन पश्येयम् मैथिलीं जनकात्मजाम् मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना रावणेन दुरात्मना अदृष्टो राक्षसेन्द्रेण अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना रावणेन दुरात्मना केनोपायेन पश्येयम् मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यम् न विनश्येत् कथं कार्यम् रामस्य विदितात्मनः रामस्य विदितात्मनः न विनश्येत् कथं कार्यम् न विनश्येत् कथं कार्यम् रामस्य विदितात्मनः रामस्य विदितात्मनः एकाम् एकश्च पश्येयम् एकामेकश्च पश्येयम् रहिते जनकात्मजाम् रहिते जनकात्मजाम् एकाम् एकश्च पश्येयम् एकामेकश्च पश्येयम् रहिते जनकात्मजाम् रहिते जनकात्मजाम् न विनश्येत् कथं कार्यम् रामस्य विदितात्मनः एकामेकश्च पश्येयम् रहिते जनकात्मजाम् भूताश्चार्था विपद्यन्ते भूताश्चार्था विपद्यन्ते देशकालविरोधिताः देशकालविरोधिताः भूताश्चार्था विपद्यन्ते भूताश्चार्था विपद्यन्ते देशकालविरोधिताः देशकालविरोधिताः विक्लवं दूतमासाद्य विप्लवं दूतमासाद्य तमः सूर्योदये यथा तमः सूर्योदये यथा विक्लवं दूतमासाद्य विप्लवं दूतमासाद्य तमः सूर्योदये यथा तमः सूर्योदये यथा भूताश्चार्था विपद्यन्ते देशकालविरोधिताः विप्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिः अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते निश्चितापि न शोभते अर्थानर्थान्तरे बुद्धिः अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते निश्चितापि न शोभते घातयन्ति हि कार्याणि घातयन्ति हि कार्याणि दूताः पण्डितमानिनः दूता पण्डितमानिनः घातयन्ति हि कार्याणि घातयन्ति हि कार्याणि दूताः पण्डितमानिनः दूता पण्डितमानिनः अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते